हरी हरी बोल. जय जगन्नाथ. जय जगन्नाथ. हरी बोला, हरी हरी बोला, हरी हरी बोला. पंचदशाध्याय श्री भगवान उवाच मूलमर्धशाखा मस्तकत्राहुराव्ययम् छन्दांसि यस्य कर्णानि जस्तवेद सवेदवे अदुःसाधु प्रसुता तस्य शाखा गुणा प्रभृता ऋषया पुराणः अदस्य मूलानि निषिद्धानि कर्मानुबन्धीनि मनस्य लभ्यते नन्दो न जाति न संप्रतिष्ठा अस्मिन् ततः पदं तत्परिमारुताभ्यन्तानि वर्तन्ते भूयः तमेव जायं प्रपद्ये यथा प्रवृत्ते प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषाध्यात्मनित्यानिवृत्तकामः तन्ते विमुक्ता सुगतसङ्गै गच्छन्ति मोहाफलमन्वयन्तानिवासयात् स्तोत्रं चक्षुस्पर्शनं दर्शनं घ्राणमेव च हरी बोला, हरी हरी बोला, हरी हरी बोला. उत्तमः पुरुषस्तन्य परमात्मे तु धौतः यो लोकोत्तमः